നമസ്തേ പ്രിയ പ്രേക്ഷക. അത്ത ശ്രീമത വേദവ്യാസന വിരചിതായാः ശ്രീമദ്ഭഗവദ്ഗീതായാः ധ്യാനയോഗമിതി षष्ठतमाध्यायद समुद्धृतः 18तमः श्लोकः अहमत्र पठामि. यदा विनिमयं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा. अद श्लोकस्य पदच्छेदः. यदा विनिमयं चित्तम् आत्मनि एव अवतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्तः इति उच्यते सदा. अनन्तरम् अन्वयः. यदा विनिमयं चित्तं सर्वकामेभ्यः निःस्पृहः आत्मनि एव अवतिष्ठते तदा युक्तः इति उच्यते. अतः परं सारांशश्च. यदा नियन्त्रितमनः सर्वकामनात् मुक्तः सन् आत्मनि एव दृढरूपेण वर्तते तदा सर्वेषु विषयेषु आशारहितं तं योगिं युक्तः अथवा योगारूढः इति उच्यते. इति श्लोकस्य आशयः. धन्यवादः.